ओं नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारुष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहनिविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्राय रम्बाय नमो नमः सर्वसिद्धिपदोऽसि तां सिद्धिबुद्धिप्रदो भव चिन्तितार्थपदस्त्वं हि सततं मोदकप्रियः सिन्दूरारूढवस्त्रेश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं या पठेद्भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मी न मुञ्चति। ॐ गङ्गणपतये नमः।